ఇప్పుడు కేవలం 7999K అప్ టు 10 kgs వరకు బరువు తగ్గి అధిక బరువు నుంచి వచ్చే ప్రధాన సమస్యలను దూరం చేసుకోండి. సీతారామ ప్రాజెక్టు ప్రారంభోత్సవంలో భాగంగా సీఎం రేవంత్ రెడ్డి అక్కడికి చేరుకున్నారు. లైవ్ లో చూద్దాం. नस्तु मनसः काममाकोतिं वाचः सत्यमसेमहे पशोनागो रूपमन्नस्य मयि श्रेयश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपश्रयन्तु सिद्धानि चिक्लेतवस मे गृहे निजदेवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः जातवेदसे सुनवाम सोममराते यदो निरहाति वेदः ओम शांति शांति शांति।
ఫ్రేమ్ పెట్టుకున్నాను ఈ లాంగ్ ఫ్రేమ్ పెట్టుకున్నాను వాటర్ రమ్మంటారు సార్ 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 బంద్ చేయాలి పెట్టండి ఏడి అది పోదాం కాడికి పోవాలా స్టాప్ వస్తున్నారా స్టార్ట్ అని ఉన్న దాన్ని స్టాప్ వద్దు दुर्भूतस्पिराष्ट्रेऽस्मिन् कीर्तिमर्धन्दरातमे चित्विपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभूते मसमुद्दिञ्च सर्वार्निर्नुतमे गृहात् गन्धद्वारान्तरादर्शान्नित्यपुष्टाङ्गरेषिणी ईश्वरेको सरलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोरिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानि दन्तुमायान्तरायाश्च बाह्या लक्ष्मीः उपयितुमान् देवजगत्कीर्तिस्तु सः दुर्भूतस्पिराष्ट्रेऽस्मिन् कीर्तिमर्धन्दरातमे चित्विपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभूते मसमुद्दिञ्च सर्वार्निर्नुतमे गृहात् गन्धद्वारान्तरादर्शान्नित्यपुष्टाङ्गरेषिणी ईश्वरेको सरलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोरिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानि दन्तुमायान्तरायाश्च बाह्या लक्ष्मीः उपयितुमान् देवजगत्कीर्तिस्तु सः दुर्भूतस्पिराष्ट्रेऽस्मिन् कीर्तिमर्धन्दरातमे चित्विपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभूते मसमुद्दिञ्च सर्वार्निर्नुतमे गृहात् गन्धद्वारान्तरादर्शान्नित्यपुष्टाङ्गरेषिणी ईश्वरेको सरलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोरिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानि दन्तुमायान्तरायाश्च बाह्या लक्ष्मीः उपयितुमान् देवजगत्कीर्तिस्तु सः दुर्भूतस्पिराष्ट्रेऽस्मिन् कीर्तिमर्धन्दरातमे चित्विपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभूते मसमुद्दिञ्च सर्वार्निर्नुतमे गृहात् गन्धद्वारान्तरादर्शान्नित्यपुष्टाङ्गरेषिणी ईश्वरेको सरलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोरिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानि दन्तुमायान्तरायाद्वारान्तरादर्शान्नित्यपुष्टाङ्गरेषिणी ईश्वरेको सर्वभूतानां तामिहोपक्वये देवजगत्कीर्तिस्तु सः दुर्भूतस्पिराष्ट्रेऽस्मिन् कीर्तिमर्धन्दरातमे चित्विपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभूते मसमुद्दिञ्च सर्वार्निर्नुतमे गृहात् गन्धद्वारान्तरादर्शान्नित्यपुष्टाङ्गरेषिणी ईश्वरेको सरलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सतां त्वां वृणे आदित्यवर्णे तपसोरिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानि दन्तुमायान्तरायाश्च बाह्या लक्ष्मीः उपयितुमान् देवजगत्कीर्तिस्तु सः दुर्भूतस्पिराष्ट्रेऽस्मिन् कीर्तिमर्धन्दरातमे चित्विपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभूते मसमुद्दिञ्च सर्वार्निर्नुतमे गृहात् गन्धद्वारान्तरादर्शान्नित्यपुष्टाङ्गरेषिणी